पदम् केवलम् ज्ञानमूर्तिम् द्वन्द्वातीतम् गगनसदृशम् तत्त्वमस्यापि लक्ष्यम् एकम् नित्यम् विमलमचलम् सर्वधी साक्षिभूतम् भावातीतम् त्रिगुणरहितम् सद्गुरुम् तम् नमामि काषाय वस्त्रम् करदण्डधारिणम् कमण्डलम् पद्मकरेण शङ्खम् चक्रम् गदाभूषितभूषणाज्ञम् श्रीपादराजम् शरणम् प्रपद्ये श्रीगणेशाय नमः श्रीदत्तात्रेयाय सच्चिदानन्दाय सर्वान्तरात्मने सद्गुरवे परब्रह्मणे नमः कदाचित् शङ्कराचार्यश्चिन्तयित्वा दिवाकरम् किम् साधितम् मया लोके पूजया स्तुतिवन्दनैः बहुकाले गते तस्य दत्तात्रेयात्मको मुनिः स्वप्ने प्रदर्शयामास सूर्यरूपमनुत्तमम् उवाच शङ्करम् तत्र पदद्रूपमधारयत् प्राप्यसे त्वम् सर्वसिद्धिकारणम् स्तोत्रमुत्तमम् उपदेक्ष्ये दत्तनाम सहस्रम् देवपूजितम् दातुम् वक्तुमशक्यम् च रहस्यम् मोक्षदायकम् जपेषु पुण्यतीर्थेषु चान्द्रायणशतेषु च यज्ञव्रतादिदानेषु सर्वपुण्यफलप्रदम् शतवारम् जपे नित्यम् कर्म सिद्धिर्न संशयः एकेनोच्चारमात्रेण तत्स्वरूपम् लभे नरः योगत्रयम् च लभते सर्वयोगान्न संशयः मातृपितृगुरूणाम् च हत्वा दोषो विनश्यति अनेन यत् किमित्युक्त्वा सौरवम् नरकम् व्रजे पठितव्यम् श्रावितव्यम् श्रद्धा भक्तिसमन्वितैः सङ्करीकृतपापैश्च मालिनीकरणैरपि पापकोटिसहस्रैश्च मुच्यते नात्र संशयः यद्गृहे संस्थितम् स्तोत्रम् दत्तनामसहस्रकम् सर्ववश्यादिकर्माणि समुच्चार्य जपे ध्रुवम् तत्तत्कार्यम् च लभते मोक्षवान् योगवान् भवेत् अस्य श्रीदत्तात्रेयसहस्रनामस्तोत्रमन्त्रस्य ब्रह्मऋषिः अनुष्टुप् छन्दः श्रीदत्तपुरुषः परमात्मा देवता ॐ हंस हंसाय विद्महे इति बीजम् सोऽहम् सोऽहम् च धीमहि इति शक्तिः हंसः सोऽहम् च प्रचोदयात् इति कीलकम् श्रीपरमपुरुष परमहंस परमात्मप्रीत्यर्थे जपे विनियोगः ध्यानम् बालाकप्रभमिन्द्रनीलजहिलम् भस्माङ्गरागोज्ज्वलम् शान्तम् नादविलीनचित्तपवनम् शार्दूलचर्माम्बरम् ब्रह्माद्यै सनकादिभिः परिवृतम् सिद्धैर्महायोगिभिः दत्तात्रेयमुपास्महे हृदि मुदा ध्येयम् सदा योगिना श्रीमान् देवो विरूपाक्षो पुराणपुरुषोत्तमः
ब्रह्मा परो यतीनाथो दीनबन्धुकृपानिधिः सारस्वतो मुनिर्मुख्यस्तेजस्वी भक्तवत्सलः धर्मो धर्ममयो धर्मी धर्मदो धर्मभावनः भाग्यदो भोगदो भोगी भाग्यवान् भानुरञ्जनः भासरो भयः भर्ता भावभूर्भवतारणः कृष्णो लक्ष्मीपतिर्देवः पारिजातापहारकः सिंहादिनिलयः शम्भुर्व्यकटाचलवासकः कोल्लापुरः श्रीजपवान् माहुरार्जितभिक्षुकः सेतुतीर्थविशुद्धात्मा रामध्यानपरायणः रामार्चितो रामगुरु रामात्मा रामदैवतः श्रीरामशिष्यो रामज्ञो रामैकाक्षरतत्परः श्रीराममन्त्रविख्याता राममन्त्राभिपारकः रामभक्तो रामसखा रामवान् रामहर्षणः अनसूयात्मजो देवदत्तश्चात्रेयनामकः सुरूपः सुमतिप्राज्ञः श्रीदो वैकुण्ठवल्लभः विरजस्थानदः श्रेष्ठः सर्वो नारायणप्रभुः कर्मज्ञकर्मनिरतः नृसिंहो वामनोच्युतः कविकाव्यो जगन्नाथो जगन्मूर्तिरनामयः मत्स्यकूर्मो वराहश्च हरिकृष्णो महास्मयः रामो रामो रघुपतिर्बुद्धः कल्की जनार्दनः गोविन्दो माधवो विष्णुः श्रीधरो देवनायकः त्रिविक्रमकेशवश्च वासुदेवो महेश्वरः सङ्कर्षणः पद्मनाभो दामोदरपरशुचिः श्रीशैलवनचारी च भागवस्थानगोविदः अहोबिलनिवासी च स्वामी पुष्करणी प्रियः कुम्भकोणनिवासी च काञ्चीवासी नरेश्वरः रसानुभोक्ता सिद्धेशः सिद्धिमान् सिद्धवत्सलः सिद्धरूपः सिद्धविधिः सिद्धाचारप्रवर्तकः रसाहारो विषाहारो गन्धकादिप्रसेवकः योगी योगपरो राजा धृतिमान् मतिमान् सुखी बुद्धिमान् नीतिमान् बालो ह्युन्मत्तो ज्ञानसागरः योगिस्तुतो योगिचन्द्रो योगिवन्द्यो यतीश्वरः योगादिमान् योगरूपो योगीशो योगिपूजितः काष्ठयोगी दृढप्रज्ञो लम्बिका योगवान् दृढः केचरश्च कलपूषा रश्मिवान् भूतभावनः ब्रह्मज्ञः सनकादिभ्यः श्रीपतिः कार्यसिद्धिमान् सृष्टा सृष्टविहीनात्मा योगज्ञो योगमूर्तिमान् मोक्षश्रीमोक्षदो मोक्षी मोक्षरूपो विशेषवान् सुखप्रदः सुखः सौख्यः सुखरूपः सुखात्मकः रात्रिरूपोदिवारूपः सन्ध्यात्मा कालरूपकः कालकालविवर्णश्च बालप्रभुरतुल्यकः सहस्रशीर्षा पुरुषो वेदात्मा वेदपारगः सहस्रचरणोऽनन्तः सहस्राक्षो जितेन्द्रियः स्थूलसूक्ष्मो निराकारो निर्मोहो भक्तमोहवान् महीयान् परमाणुश्च जितक्रोधो भयापः योगानन्दप्रदाता च योगो योगविशारदः नित्यो नित्यात्मवान् योगी नित्यपूर्णो निरामयः दत्तात्रेयो देवदत्तो योगी परमभास्करः अवधूतः सर्वनाथः सत्कर्ता पुरुषोत्तमः ज्ञानी लोकविभुक्तान्तः शीतोष्णसमबुद्धकः विद्वेषी जनसंहर्ता धर्मबुद्धिर्विचक्षणः नित्यतृप्तो विशोकश्च द्विभुजः कामरूपकः कल्याणोऽभिजनो धीरो विशिष्टः सुविचक्षणः श्रीभागवताथज्ञो रा
ಅಧ್ಯಯನ ವಿಶೇಷವಾನ್ ಅಷ್ಟಾದಶ ಪುರಾಣಜ್ಞ ಷಡ್ದರ್ಶನ ವಿಜೃಂಭಕ ನಿರ್ವಿಕಲ್ಪ ಸುರಶ್ರೇಷ್ಠೋ ಯುತ್ತಮೋ ಲೋಕ ಪೂಜಿತ ಗುಣಾತೀತ ಪೂರ್ಣ ಗುಣೇ ಬ್ರಹ್ಮಣ್ಯೋ ದ್ವಿಜ ಸಂವೃತ ದಿಗಂಬರೋ ಮಹಾಜ್ಞೇಯೋ ವಿಶ್ವಾತ್ಮಾತ್ಮ ಪರಾಯಣ ವೇದಾಂತ ಶ್ರವಣೋ ವೇದಿ ಕಲಾವಾನ್ ನಿಷ್ಕಲತ್ರವಾನ್ ಮಿತ ಭಾಷ್ಯ ಮಿತಾಭಾಷಿ ಸೌಮ್ಯೋ ರಾಮೋ ಜಯ ಶಿವ ಸರ್ವಜಿತ್ ಸರ್ವತೋ ಭದ್ರೋ ಜಯ ಕಾಂಕ್ಷಿ ಸುಖಾವಹ ಪ್ರತ್ಯರ್ಥಿ ಕೀರ್ತಿ ಸಂಹರ್ತ ಮಂದರಾರ್ಚಿತ ಪಾದುಕ ವೈಕುಂಠವಾಸಿ ದೇವೇಶೋ ವಿರಜಸ್ತಾನ ಮಾನಸ ಶ್ರೀಮೇರುನಿಲಯೋ ಯೋಗಿ ಬಾಲಾರ್ಥ ಸಮಕಾಂತಿಮಾನ್ ರಕ್ತಾಂಗ ಶ್ಯಾಮಲಾಂಗಶ್ಚ ಬಹುವೇಷೋ ಬಹುಪ್ರಿಯ ಮಹಾಲಕ್ಷ್ಮ್ಯನ್ನ ಪೂರ್ಣೇಶ ಸ್ವಧಾಕಾರೋ ಯತೀಶ್ವರ ಸ್ವರ್ಣ ರೂಪ ಸ್ವರ್ಣದಾಯಿ ಮೂಲಿಕಾ ಯಂತ್ರ ಕೋವಿದ ಅನೀತ ಮೂಲಿಕಾ ಯಂತ್ರೋ ಭಕ್ತ ಭೀಷ್ಟ ಪ್ರದೋ ಮಹಾನ್ ಶಾಂತಾಕಾರೋ ಮಹಾಮಾಯೋ ಮಾಹುರಸ್ಥೋ ಜಗನ್ಮಯ ಬದ್ಧಾಸನಶ್ಚ ಸೂಕ್ಷ್ಮಾಶಿ ಮಿತಾಹಾರೋ ನಿರುದ್ಯಮ ಧ್ಯಾನಾತ್ಮ ಧ್ಯಾನ ಯೋಗಾತ್ಮ ಧ್ಯಾನಸ್ಥೋ ಧ್ಯಾನ ಸತ್ಪ್ರಿಯ ಸತ್ಯ ಧ್ಯಾನ ಸತ್ಯಮಯ ಸತ್ಯ ರೂಪೋ ನಿಜಾಕೃತಿ ತ್ರಿಲೋಕ ಗುರುರೇಕಾತ್ಮ ಭಸ್ಮೋ ಧೂಲಿಕ ವಿಗ್ರಹ ಪ್ರಿಯಾ ಪ್ರಿಯ ಸಮಪೂರ್ಣೋ ಲಾಭ ಲಾಭ ಸಮಪ್ರಿಯ ಸುಖ ದುಃಖ ಸಮೋ ಹ್ರೀಮಾನ್ ಹಿತ ಹಿತ ಸಮಪರ ಗುರುರ್ಬ್ರಹ್ಮ ವಿಷ್ಣುಶ್ಚ ಮಹಾವಿಷ್ಣು ಸನಾತನ ಸದಾಶಿವೋ ಮಹೇಂದ್ರಶ್ಚ ಗೋವಿಂದೋ ಮಧುಸೂದನ ಕರ್ತಾಕಾರಯಿತ ರುದ್ರ ಸರ್ವಚಾರೀತು ಯಾಚಕ ಸಂಪತ್ಪ್ರದೋ ವೃಷ್ಟಿರೂಪೋ ಮೇಘರೂಪಸ್ತಪ ಪ್ರಿಯ ತಪೋ ಮೂರ್ತಿಸ್ತಪೋ ರಾಶಿಸ್ತಪಸ್ವೀ ಚ ತಪೋಧನ ತಪೋಮಯಸ್ತಪ ಶುದ್ಧೋ ಜನಕೋ ವಿಶ್ವಸೃದ್ವಿಧಿಃ ತಪಸ್ಸಿದ್ಧಸ್ತಪ ಸಾಧ್ಯಸ್ತಪ ಕರ್ತಾ ತಪ ಕ್ರತುಃ ತಪಶ್ಯಮಸ್ತಪ ಕೀರ್ತಿಸ್ತಪೋದಾರಸ್ತಪೋತ್ಯಯಃ ತಪೋರೇತಸ್ತಪೋ ಜ್ಯೋತಿಸ್ತಪಾತ್ಮಾ ಚಾಂದ್ರಿನಂದನಃ ನಿಷ್ಕಲ್ಮಷೋ ನಿಷ್ಕಪಟೋ ನಿರ್ವಿಘ್ನೋ ಧರ್ಮಭೀರುಕಃ ವೈದ್ಯುತಸ್ತಾರಕಃ ಕರ್ಮ ವೈದಿಕೋ ಬ್ರಾಹ್ಮಣೋ ಯತಿಃ ನಕ್ಷತ್ರತೇಜೋ ದೀಪ್ತಾತ್ಮಾ ಪರಿಶುದ್ಧೋ ವಿಮತ್ಸರಃ ಜಟೀ ಕೃಷ್ಣಾಜಿನಪದೋ ವ್ಯಾಘ್ರಚರ್ಮಧರೋ ವಶೀ ಜಿತೇಂದ್ರಿಯಶ್ಚೀರವಾಸಿ ಶುಕ್ಲವಸ್ತ್ರಾಂಬರೋ ಹರಿಃ ಚಂದ್ರಾನುಜಶ್ಚಂದ್ರಮುಖ ಶುಕಯೋಗೀ ವರಪ್ರದಃ ದಿವ್ಯಯೋಗೀ ಪಂಚತಪೋ ಮಾಸರ್ತು ವತ್ಸರಾನನಃ ಭೂತಜ್ಞೋ ವರ್ತಮಾನಜ್ಞ ಏವಜ್ಞೋ ಧರ್ಮವತ್ಸಲಃ ಪ್ರಜಾಹಿತಸರ್ವಹಿತೋ ನಿಂದ್ಯೋ ಲೋಕವಂದಿತಃ ಆಕುಂಚಯೋಗ ಸಂಬದ್ಧೋ ಮಲಮೂತ್ರರಸಾಧಿಕಃ ಕನಕೀಭೂತಮಲವಾನ್ ರಾಜಯೋಗ ವಿಚಕ್ಷಣಃ ಶಕಟಾದಿವಿಶೇಷಜ್ಞೋ ಲಂಬಿತಾನೀತಿ ತತ್ಪರಃ ಪ್ರಪಂಚರೂಪೀ ಬಲವಾನ್ ಏಕಕೌಪೀನ ವಸ್ತ್ರಕಃ ದಿಗಂಬರಸ್ವೋತ್ತರೀಯ ಸಜಟ ಸಕಮಂಡಲುಃ ನಿರ್ದಂಡಶ್ಚಾಸಿ ದಂಡಶ್ಚ ಸ್ತ್ರೀವೇಷ ಪುರುಷಾಕೃತಿಃ ತುಳಸೀಕಾಶ್ಚ ಮಾಲೀ ಚ ರೌದ್ರಸ್ಫಟಿಕಮಾಲಿಕಃ ನಿರ್ಮಾಲಿಕಃ ಶುದ್ಧತರ ಸ್ವೇಚ ಅಮರವಾನ್ ಪರಃ ಊರ್ಧ್ವಪುಂಡ್ರಸ್ತ್ರಿಪುಂಡ್ರಾಂಕೋ ದ್ವಂದ್ವಹೀನಃ ಸುನಿರ್ಮಲಃ ನಿರ್ಜಟಸ್ಸ ಜಟೋ ಹೇಯೋ ಭಸ್ಮಶಾಯೀ ಸುಭೋಗವಾನ್ ಮೂತ್ರಸ್ಪರ್ಶೋ ಮಲಸ್ಪರ್ಶೋ ಜಾತಿಹೀನ ಸುಜಾತಿಕಃ ಅಭಕ್ಷ್ಯ ಭಕ್ಷ್ಯೋ ನಿರ್ಭಕ್ಷ್ಯೋ ಜಗದ್ವಂದಿತ ದೇಹವಾನ್ ಭೂಷಣೋ ದೂಷಣ ಸಮಕಾಲಕಾಲೋ ದಯಾನಿಧಿಃ ಬಾಲ ಪ್ರಿಯೋ ಬಾಲ ರುಚಿರ್ಬಾಲವಾನ ವಿಬಾಲಕಃ ಬಾಲ ಕ್ರೀಡೋ ಬಾಲರಥೋ ಬಾಲ ಸಂಘವೃತೋ ಬಲಿ ಬಾಲಲೀಲಾ ವಿನೋದಶ್ಚ ಕರ್ಣಾಕರ್ಷಣಕಾರಕಃ
त्रयानीतव निपण्यो गुणसूपादिभक्षतः बालभद्गीतसंहृष्टो मुष्टियुद्धकरश्चलः अदृश्यो दृश्यमानश्च द्वन्द्वयुद्धप्रवर्तकः पलायमानो बालाढ्यो बालहासस्सुसङ्गतः प्रत्यागत पुनर्गच्छं शक्रवद्गमनाकुलः चोरभद्रित संवत्सो जनतार्तिकदेहवान् प्रहसन् प्रवदन् दत्तो दिव्यमङ्गलविग्रहः मायाबालश्च मायावी पूर्णलीलो मुनीश्वरः माहुलेशो विशुद्धात्मा यशस्वी कीर्तिमान् युवा सविकल्पः सच्चिदाभो गुणवान् सौम्यभावनः पिनाकी शशिमौली च वासुदेवो दिवस्पतिः शुशिरः सूर्यतेजश्च श्रीगम्भीरोष्ट उन्नतिः दश पद्मा त्रिशीर्षश्च त्रिभिर्व्याप्तो दिशुक्लवान् त्रिधमश्च त्रिकात्मश्च त्रिलोकश्च त्रयम्बकः चतुर्द्वन्द्वस्त्रियवनस्त्रिकामोऽहम् च वाहनः चतुष्कलश्चतुर्दंष्ट्री गतिशम्भुः प्रियाननः चतुर्मतिर्महादंश्रो वेदाङ्गो चतुराननः पञ्चशुद्धो महायोगी महाद्वादशवानकः चतुर्मुखो नरतनुर्हृदयश्चाष्टवंशवान् चतुर्दश समद्वन्द्वो मुकुराङ्गो दशांशवान् वृषाङ्गो वृषभारूढश्चन्द्रतेजः सुदर्शनः सामप्रियो महेशानश्चिदाकारो नरोत्तमः दयावान् करुणापूर्णो महेन्द्रः स महेश्वरः वीरासनसमासीनो रामो रामपरायणः इन्द्रो मन्निर्यमत्कालो निर्वृतिर्वरुणो यमः वायुश्च रुद्रश्चेशानो लोकपालो महायशः यक्षगन्धर्वनागाश्च किन्नरः शुद्धरूपकः विद्याधरश्चाहिपतिश्चारणपन्नगेश्वरः चण्डिकेशप्रचण्डश्च घण्टानादरथप्रियः वीणाध्वनिर्वैनतेयो नारदस्तुम्बुरुर्हरः वीणाप्रचण्डसौन्दर्यो राजीवाक्षश्च मन्मतः चन्द्रो दिवाकरो गोपकेसरी सोमसोदरः सनकशुभयोगी च नन्दी षण्मुखरागतः गणेशो विघ्नराजश्च चन्द्राभो विजयो जयः अतीतकालचक्रश्च तामसकालदण्डवान् विष्णुचक्रस्त्रिशूलेन्द्रो ब्रह्मदण्डो विरुद्धकः ब्रह्मास्त्ररूपो सत्येन्द्र कीर्तिमान् गोपतिर्भवः वसिष्ठो वामदेवश्च जाबाली कण्वरूपकः संवर्तरूपो मौद्गल्यो मार्कण्डेयश्च काश्यपः त्रिजडो गाढ्यरूपी च विशनाथो महोदयः त्वष्टा निशाकरः कर्म काश्यपश्च त्रिरूपवान् जमदग्निः सर्वरूपः सर्वनादो यतीश्वरः अश्वरूपी वैद्यपतिर्गरकण्ठोऽम्बिकार्चितः चिन्तामणिकल्पवृक्षो रत्नादिर्वुदभिप्रियः महामण्डूकरूपी च कालाग्निः समविग्रहः आधारशक्तिरूपी च कूर्मपञ्चाग्निरूपकः क्षीरार्णवो महारूपो वराहश्च धृतावनिः ऐरावतो जनः पद्मो वामनः कुमुदात्मवान् पुण्डरीकः पुष्पदन्तो मेघच्छन्नो भ्रचारकः सितोत्पलाभो द्युतिमान् दृढोरस्कः सुरार्चितः पद्मनाभः सुनाभश्च दशशीर्षशतोदरः अवाङ्मुखो पञ्चवक्त्रो रक्षाख्यात्मादिरूपकः स्वर्णमण्डलसञ्चारी वेदिस्थः सर्वपूजितः स्वप्रसन्न प्रसन्नात्मा स्वभक्ताभिमुखो मृदुः अवाहितः संविजो वरदो ज्ञानवत्सितः शालिग्रामात्मको ध्यातो रत्नसिंहासनस्थितः अर्घ्यप्रियः पाद्यतुष्टश्चाचरम्यार्चितपादुकः पञ्चामृतस्नानविधिः शुद्धोदकसुसञ्चितः गन्धाक्षतसुसंवृतः पुष्पालङ्कारभूषणः
अङ्गपूजा प्रियः सर्वो महाकीर्तिर्महाभुजः नाम पूजा विशेषज्ञः सर्वनामस्वरूपकः धूपितो दिव्यधूपात्मा दीपितो बहुदीपवान् बहुनैवेद्य संहृष्टो नीराजन विराजितः सर्वातिरञ्जितानन्दः सौख्यबान्धवलार्जुनः विरागो निर्विरागश्च यज्ञाचार्यो विभूतिकः उन्मत्तो भ्रान्तचित्तश्च शुभचित्तः शुभाहुतिः सुरैरिष्टो लघिष्ठश्च बहिष्टो बहुदायकः महिष्टः सुमहौजाश्च बलिष्ठः सुप्रतिष्ठितः काशीगङ्गाम्बुमज्जश्च कुलश्रीमन्त्रजापकः शिखुरान्वितबालश्च सर्वावलिप्तभूतिकः अनादिनिधनो ज्योतिर्भागवाद्यः सनातनः तापत्रयोपशमनो मानवासो महोदयः ज्येष्ठश्रेष्ठो महारौद्रकालमूर्तिसुनिश्चयः ऊर्ध्वः समूर्ध्वलिङ्गश्च हिरण्यो हेमलिङ्गवान् सुवर्णस्वर्णलिङ्गश्च दिव्यमूर्तिर्बृहस्पतिः दिव्यलिङ्गो भवो भव्यः सर्वलिङ्गस्तु सर्वतः शिवलिङ्गः शिवो मायोर्ज्वलस्थूलज्वलिङ्गवान् आत्मा चैवात्मलिङ्गश्च परमो लिङ्गपारगः सोमः सूर्यः सर्वलिङ्गः पाणियन्त्रपवित्रवान् सद्यो जातस्तपोरूपो भवोद्भवानीश्वरः तत्सविद्रूपसविता वरेण्यश्च प्रचोदयात् दूरदृष्टिर्दूरगतो दूरश्रवणदर्पितः योगपीठस्थितो विद्वान्नमस्कारितदासभः नमस्कृतशृणश्चापि वज्रकुष्ट्यातिभीषणः ज्वलन्मुखप्रतीवाणी सखड्गो द्राविडप्रजः पशुघ्नश्च रसोन्मत्तो रसोर्ध्वमुखरञ्जितः रसप्रियो रसात्मा च रसरूपी रसेश्वरः रसादिदैवतो भौमो रसाङ्गो रसभावनः रसोन्मदो रसकरो रसेन्द्रो रसपूजकः रससिद्धः सिद्धरसो रसद्रव्यो रसोन्मुखः रसाङ्गितो रसापूर्णो रसदो रसिको रसि गन्धकादस्तालकादो गौरस्फटिकसेवनः कार्यसिद्धः कार्यरुचिर्बहुकार्यो न कार्यवान् अभेदीजनकर्ता च शङ्करचक्रगदाधरः कृष्णाजिनकिरीटी च श्रीकृष्णाजिनकञ्चुकः मृगयायी महेन्द्रश्च गजरूपी गजेश्वरः दृढव्रतः सत्यवादी कृतज्ञो बलवान् बलः गुणवान् कार्यवान् दान्तकृतशोभो दुरासदः सुकालो भूतनिहितः समर्थश्चाण्डनायकः सम्पूर्णदृष्टिरक्षुभ्यो जनकप्रियदर्शनः नियतात्मा पद्मधरो ब्रह्मवाञ्चानुसूयकः उञ्च वृत्तिरनीशश्च राजभोगी सुमालिकः सुकुमारो जराहीनो चारघ्नो मञ्जुलेक्षणः सुपादस्वङ्गुलीकश्च सुजङ्गः शुभजानुकः शुभोरुशुभलिङ्गश्च सुनाभो जगनोत्तमः सुपार्श्वः सुस्तनो नीलः सुवक्षश्च सुजानुकः नीलग्रीवो महासन्धो सुभुजो दिव्यजङ्घकः सुहस्तरेको लक्ष्मीवान् दीर्घपृष्ठो यतिश्चलः उन्मीलितोन्मीलितश्च विशालाक्षश्च शुभ्रकः शुभमद्यः शुभालश्च शुशिरानीलरोमकः बिम्बोष्टः शुभ्रदन्तश्च विद्युज्जिह्वासुकालकः दीर्घनासः सुधाम्राक्षः सुखपोलः सुकन्यकः विशिष्टग्रामनिस्कन्दः शिशिवर्णो विभावसुः कैलासेशो विचित्रज्ञो वैकुण्ठेन्द्रो विचित्रवान् मनसेन्द्रश्चक्रवालो महेन्द्रो मन्दराधिपः मलयो विन्ध्यरूपश्च हिमवान् मेरुरूपकः सुवेशो नव्यरूपात्मा मैनाको गन्धमादनः सिंहाचलश्च वेदाद्री श्रीशैलक्रकचात्मकः नानाचलश्चित्रकूटो दुर्वासो पर्वतात्मजः यमुना कृष्णवेणीशो भद्रेशो गौतमीपतिः गोदावरीशो गङ्गात्मा शोणकः कौशिकीपतिः
नर्मदेशस्तु कावेरी ताम्रपर्णीश्वरो जटी सरिद्रूपो नदात्मा च समुद्रा सरिदीश्वरः प्रादिनीश पावनीशो नलिनीशस्तु चक्षुमान् सीता नदीपतिः सिन्धुरेवेशी मुरलीपतिः लवणेक्षुः क्षीरनिधिः सुराद्भिः सर्पिरम्बुदिः दयाद्भिः शुद्धजलदिस्तत्त्वरूपी धनाधिपः भूपालमधुरागज्ञो मालवीरागकोविदः पौण्ड्रक्रियाज्ञशीरागो नानारागान्नवान्तकः वेदादिरूपो ग्रीन्रूपो ग्रूम्रूपक्लीम्बिकारकः भ्रूमयक्लीमयो प्रज्ञो हुम्मयत्रोमयो भटः भ्रीमयो लुङ्मयो लाङ्गो गम्मयः खम्मयः खगः खम्मयो ञम्मयश्चाङ्गो बीजाङ्गो बीजजम्मयः जङ्करशङ्करष्टङ्गो डङ्करो डङ्करोऽणुकः टङ्करस्तङ्करस्तुङ्गो द्रामुद्रारूपकः सुदः दक्षो दण्डी दानवघ्नो अप्रतिद्वन्द्ववामदः धं रूपाणं स्वरूपश्च पङ्कजाक्षश्च फम्मयाः महेन्द्रो मधुभोक्ता च मन्दरेतास्तु भम्भयः रम्मयोरिङ्करो रङ्गो लङ्करः पम्मया शूरः शङ्करः षण्मुखो हंसः शङ्करः शङ्करोऽक्षयः ओमित्येकाक्षरात्मा च सर्वबीजस्वरूपकः श्रीकरः श्रीपदः श्रीश श्रीनिधिः श्रीनिकेतनः पुरुषोत्तमः सुखी योगी दत्तात्रेयो हृदि प्रियः तत्संयुतः सदा योगी धीरतन्त्रः सुसाधकः पुरुषोत्तमो यदि श्रेष्ठो दत्तात्रेयः सखीत्ववान् वसिष्ठवामदेवाभ्याम् दत्तः पुरुष ईरितः यावत् तिष्ठते ह्यस्मिन् तावत् तिष्ठति तत्सुखः यैदम् श्रुणुया नित्यम् ब्रह्म सायुज्यताम् व्रजेत् भुक्तिमुक्तीकरम् तस्य नात्र कार्यविचारणा आयुष्मत्पुत्रपौत्रांश्च दत्तात्रेयप्रदर्शयेत् धन्यम् यशस्यमायुष्यम् पुत्रभाग्यविवर्धनम् करोति लेखनादेव परार्थम् वा न संशयः यत्करोत्युपदेशम् च नाम दत्तसहस्रकम् स च याति च सायुज्यम् श्रीमान् श्रीमान्न संशयः पठनाश्रवणाद्वापि सर्वान् कामानवाप्नुयात् कल्चरत्वम् कार्यसिद्धिम् योगसिद्धिमवाप्नुयात् ब्रह्म राक्षसवेतालैः पिशाचैकामिनी सुखैः पीडाकरैः सुखकरैः ग्रहैः दुष्टैर्न बाध्यते देवैः पिशाचैर्मुच्येत सकृतचारणेन तु यस्मिन् देशे स्थितम् चेतत् पुस्तकम् दत्तनामकम् पञ्चयोजनविस्तारम् रक्षणम् नात्र संशयः सर्वबीजसमायुक्तम् स्तोत्रम् नाम सहस्रकम् सर्वमन्त्रस्वरूपम् च दत्तात्रेयस्वरूपकम् एकवारम् पठित्वा तु ताम्रपात्रे जलम् स्पृशेत् पीत्वा चेत् सर्वरोगैश्च मुच्यते नात्र संशयः स्त्रीवश्यम् पुरुषवश्यम् राजवश्यम् जयावहम् सम्पर्प्रदम् मोक्षकरम् पटे नित्यमतन्वितः लीयन्तेऽस्मिन् प्रपञ्चार्थान् वैरिशोकाधिकारितः पठनात्तु प्रसन्नोऽहम् शङ्कराचार्य बुद्धिमान् भविष्यति न सन्देहः पठितः प्रातयो महान् उपदेशे सर्वयोगान् लम्बिकादि बहून् वरान् दत्तात्रेयस्तथेत्युक्त्वा स्वप्ने चान्तरधीयत स्वप्नायुत्थाय चाचार्यो विस्मयम् परमम् गतः स्वप्नोपदिष्टम् तम् स्तोत्रम् दत्तात्रेयेण योगिना सहस्रनामकम् दिव्यम् पठित्वा योगवान् भवेत् ज्ञानयोगयति त्वम् च परकाय प्रवेशनम् बहुविद्या केचर त्वम् दीर्घायुस्तप्रसादतः तदारभ्य भुवि श्रेष्ठ प्रसिद्धश्च भवद्यति इति श्रीशङ्कराचार्यस्वप्नावस्थायाम्
दत्तात्रेयोपदिष्टम् सकलपुराणवेदोक्तप्रपञ्चार्थसारवत्स्तोत्रम् सम्पूर्णम् ॐ शान्तिः शान्तिः शान्तिः।